નયન જોઈતા અર્પિતા પુસ્તક ચડાવી દો ત્યાં
ओम देवी स्वाहा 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 ओम नमो भगवते वासुदेवाय स्वाहा ओम नमो भगवते वासुदेवाय स्वाहा समर्पयामि गुरुप्रसादं समर्पयामि गुरुदत्तार्थे वन्दं समर्पयामि उपवासार्थे ताम्बूलफलं पुण्यफलं समर्पयामि प्रियदान नमः स्वाहा इदं मग्ने शिष्यकृते नमः स्वाहा इदं मग्ने नमः ओम स्वाहा इदं मग्ने नमः ओम स्वाहा इदं जग्याय नमः समन्वितं ध्यानसायं नमः सुप्राणं ध्यानसायं नमः ओम दये विशेषाय नमः ओम धराय थोड़ा हाँ समर्पण करून सर अहवयामि स्थापयामि कालाय नमः कालम् अहवयामि स्थापयामि ओम चित्रगुप्ताय नमः चित्रगुप्तम् अहवयामि स्थापयामि ओम अग्नये नमः अग्निम् अहवयामि स्थापयामि ओम अजभ्यो नमः अपः अहवयामि स्थापयामि ओम पृथिव्यै नमः पृथिवीम् अहवयामि स्थापयामि ओम नारायणाय नमः नारायणम् अहवयामि स्थापयामि ओम इंद्राय नमः इन्द्राणिम् अहवयामि स्थापयामि ओम इंद्राण्यै नमः इन्द्राणिम् अहवयामि स्थापयामि ओम प्रजापतये नमः प्रजापतिम् अहवयामि स्थापयामि ओम सर्पेभ्यो नमः सर्पान् अहवयामि स्थापयामि ओम ब्रह्मणे नमः ब्रह्मम् हवयामि स्थापयामि ओम गणेशाय नमः गणेशम् हवयामि स्थापयामि ओम दुर्गाय नमः दुर्गम् हवयामि स्थापयामि ओम वायवे नमः वायुम् हवयामि स्थापयामि ओम आकाशाय नमः आकाशम् हवयामि स्थापयामि ओम अस्मिभ्यां नमः स्मिग्धम् हवयामि स्थापयामि ओम वास्तुपतये नमः नीलाधिरोहते पूर्वस्वस्वामी देवताभ्यो पद्यं समर्पयामि हृद्यं ओम अमुकाजास्तमुखिणेः बृहस्पते प्रशुष्कस्थानो वञ्चन्मको वचः इदं फलं मया देव स्थापितं गुरुतस्तव तेन मे सफला प्राप्ति भवे जन्मनि जन्मनि कलिङ्गकोशारकसंयुताय संवेदनारङ्गसमन्वितानि सोनानि केरानि सदानि मानि फलानि ते देवी समर्पयामि આનાથી રોગ દૂર થાય स्वाहा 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 ओम नारसिंह विराय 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 स्वाहा सुदानमं करणं नमस्काय सुदं प्रियं स्वाहा ओम रोगान शेखर अवदुष्टर श्रमशकनाल विश्वतम रामेश्वरं पुष्पमित्रं उर्वरकमित्रं तुलसीमाता स्वाहा ओम चंपकं जिजामेश्वरं पुष्पमित्रं पूर्वार्कमित्रं तुलसीमाता स्वाहा त्र्यंबकं रामेश्वरं पुष्पमित्रं उर्वरकमित्रं तुलसीमाता स्वाहा ओम चंपकं जिजामेश्वरं पुष्पमित्रं पूर्वार्कमित्रं तुलसीमाता स्वाहा सर्वगतं विमुक्त धन्यानि सदानमनि सुप्रसादं भविष्यति संसय स्वाहा ओम सर्वमातानि धन्यानि सदानमनि सुप्रसादं भविष्यति स्वाहा सर्वगतं विमुक्त धन्यानि सदानमनि सुप्रसादं भविष्यति संसय स्वाहा ओम सर्वमातानि धन्यानि सदानमनि सुप्रसादं भविष्यति स्वाहा सर्वगतं विमुक्त धन्यानि सदानमनि सुप्रसादं भविष्यति संसय स्वाहा ओम सर्वमातानि તમને રોચલો આવી આઈનમાંથી નીકળી ગયું શાક સુરણનું ઘીમાં કીધું શાક સુરણનું ઘીમાં કીધું તોય ન થાય સબુરી બીજું રે કાંઈ ખાધું નથી રે બીજું રે કાંઈ ખાધું નથી આટલું ખાધું પછી આગળ
ધીરે ધીરે સમય ગયો, આજ 11 છે, ભૂખ લાગેલી હોય, લાગ્યા કરે. સાંજ પડી ત્યારે વેફર સાથે થોડો કેવડો લીધો, દૂધવાળી બાસુદી બનાવી, દૂધવાળી બાસુદી બનાવી, જરા મનને કરવા રાજી. બીજું રે કાંઈ ખાધું નથી રે, બીજું રે કાંઈ ખાધું નથી. ફરતા ફરતા કેળા પપૈયા, દ્રાક્ષની સાથે કેરી. હમણાં આવે છે કેરીનો રસ, કે આવ્યો કે નહીં જોજો, કે ના નથી આવ્યો હજુ તો, કે મોંઘો રે ભલે મોંઘો રે લેતા હો, 11 છે. સાંજ પર ફરતા ફરતા કેળા પપૈયા